तम गुणत्रयातीतः तमवस्थात्रयातीतः तम देहत्रयातीतः तम कालत्रयातीतः तम मूलाधारस्थितोऽसि नित्यं तम शक्तित्रयात्मकः त्वां योगिनोऽध्यायन्ति नित्यं त्वं ब्रह्मा त्वं विष्णुस्त्वं रुद्रस्त्वमिन्द्रस्त्वमग्निस्त्वं वायुस्त्वं सूर्यस्त्वं चन्द्रमायुस्त्वं गणादेन पूर्वमुच्चार्य वर्णादेयस्तदनन्तरम् अनुस्वारः परतरः अर्धेन्दुरसितम् तारेणोर्ध्वम् एतत्तवमनुस्वरूपम् गकारपूर्वरूपम् अकारो मध्यमरूपम् अनुस्वारशान्तरूपम् बिन्दोत्तररूपम् नादः सन्धानम् संविदा सन्धिः शैषा गणेश विद्या गणकर्षिः निचित गायत्री छन्दः श्रीमहागणपतिर्देवता ॐ गणपतये नमः। एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्तिः प्रचोदयात्। एकदन्तं चतुर्हस्तं वासमङ्कुशधारिणं रदं च वरदं हस्ते विभ्राणं मूषकध्वजं रक्तं लम्बोदरं शूर्पकर्णकं रक्तवाससं गन्धानुलिप्ताङ्गं रक्तपुष्पैः सुपूजितं भक्तानुकम्पिनं देवं जगत्कारणमच्युतम् आविर्भूतं च सृष्टादो प्रकृतेः पुरुषात् परम् एवं ध्यायति यो नित्यं स योगी योगिनां परः। नमो व्रातपतये नमो गणपतये नमः प्रमदपतये नमस्ते अस्तु लम्बोदर ऐकदन्ताय विघ्नविनाशिने शिवसुताय श्रीवरदमूर्तये नमः। हरिः ओम्।